ॐ श्री गुरुभ्यो नमः। हरिः ॐ। ॐ नमो भगवते वासुदेवाय। ॐ श्री कृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयं त्रयोदशं दशकं हिरण्याक्षवधवर्णनम्। हिरण्याक्षं तावत् वरदभवदन्वेषण परं चरन्तं सांवर्ते पयसि निजजङ्घा परिमिते भवद्भक्तो गत्वा कपटपटुधीर्नारदमुनिः शनैरुचे नन्दन् दनुजमपि निन्दं स्तव बलम् समायावी विष्णुः हरति भवदीया वसुमती प्रभो कष्टं कष्टं किमिदमिति तेनाभिगदितः नदन् क्वासौ विदितमुनिना दर्शितपतः भवन्तं सम्प्राप धरणिधरमुद्यन्तमुदकात् अहो आरण्योऽयं मृग इति हसन्तं बहुतरैः दुरुक्तैर्विध्यन्तं दितिश्रुतमवज्ञाय भगवन् महीं दृष्ट्वा दंष्ट्रा शिरसि चकितां स्वेन महसा पयोधावाधाय प्रसभमुदयुङ्क्ता मृतविधौ गदापानौ दैत्ये तोऽपि हि गृहीतो न तगदः नियुद्धेन क्रीडन् घटघटरवोद्घुष्टवियता रनालोकौत्सुक्यान् मिलति सुरसङ्ख्ये द्रुतममुं निरुन्ध्या सन्ध्यात्तः प्रथममिति धात्रा जगदिशे गदोन्मर्दे तस्मिन् तव खलु गदायान्ति भुवो गदाघातात् भूमौ जडिति पतितायामहह भोः मृदुस्मेरायस्त्वं दनुजुकुल निर्मूलनचनं महाचक्रं स्मृत्वा करभुवि दधानोरुरुचिषे ततः शूलङ्काल प्रतिमऋषि दैत्ये विसृजति त्वयि छिन्दत्येन करकलितचक्रप्रहरणात् समारुष्टो मुष्ट्या स खलु विदितं त्वां समतनोत् गलन्माये माया त्वयि किल जगन्मोहनकरीः भवच्चक्रज्योतिष्करलवनिपातेन विधुते ततो माया चक्रे विदतघनरोषान्धमनसम् गरिष्ठाभिर्मुष्टिप्रहृतिभिरभिघ्नन्दमसुरम् कराग्रेण स्वेन श्रवणपदमूले निरवधीः महाकायः सोऽहं तव करसरोज प्रमथितः गलद्रक्तो वक्त्रादपतदुषिभिः श्लाघितः तिः तदा त्वामुत्थाम प्रमदभरविद्योतिहृदयाः मुनीन्द्रासान्द्राभिः स्तुतिभिरनुवन्नध्वरतनुम् त्वयि छन्दो रोमस्वपि कुशगनचक्षुषि घृतं चतुर्होतारोङ्घ्रौ सृगपि वदने चोदरगिरा गृहाजिह्वायान्ते परपुरुषकर्णी च चमसः विभो सोमो वीर्यं वरदगरदेशेऽप्युपसदः मुनीन्द्रैरित्यादिस्तवनमुखरैर्मोदितमनाः महीयस्या मूर्त्या विमलतरकीर्त्या च विलसन् स्वधिष्ण्यं सम्प्राप्तः सुकरसविहारी मधुरिपो निरुन्ध्यारोगं मे सकलमपि वाताल्लयपते इति श्रीमन्नारायणीये हिरण्याक्षवधवर्णनं नाम त्रयोदशं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते। ॐ नमो भगवते वासुदेवाय। ॐ श्रीकृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयं त्रयोदशं दशकं हिरण्याक्ष वधवर्णनम्। हिरण्याक्षं तावद्वरद भवदन्वेषण परं चरन्तं सांवर्ते पयसि निज जङ्घा परिमिते भवद्भक्तो गत्वा कपटपटुधीर् नारदमुनिः शनैरुचे नन्दन् दनुजमपि निन्दं स्तव बलम् समायावी विष्णुर्हरति भवदीयां वसुमतीं प्रभो कष्टं कष्टं किमिदमिति तेनाभिगदितः नदन् क्वासौ क्वासाविति स मुनिना दर्शितपतः
భవంతం సాంప్రాపద్ధరణిధర ముద్యంతముదకాత్ అహో ఆరణ్యోయం మృగ ఇతి అసంతం బహుతరైః దురుక్తైర్విద్యంతం దితిసుతమవజ్ఞాయ భగవన్ మహీం దృష్ట్వా దంష్ట్రా శిరసి చకితాం స్వేన మహసా పయోధావాధాయ ప్రసభముద యుక్తా మృద విధౌ గదా పాణౌ దైతే త్వమపి గృహీతోన్నత గదః నియుద్ధేన క్రీడన్ ఘట ఘట రవోద్గుష్ట వియత రణాలోకత్సుఖ్యాన్ విలతి సుర సంఘే ధృతమముం నిరుంధ్య సంధ్యాత ప్రథమమితి ధాత్ర జగదిశే జగోన్మర్దే తస్మింస్తవ ఖలు గదయాం దితిభువః గదాఘాతాద్ భూమౌ ఝటితి పతితాయ మహః భోః మృదుస్మేరాస్యస్త్వం ధనుజకుల నిర్మూలన చణం మహాచక్రం స్మృత్వా కరభువి దధాను రురుచిషే తతః శూలంకాల ప్రతిమ ఋషి దైత్యే విసృజతి త్వయి చింతత్యేన కరకలిత చక్ర ప్రహరణా సమారుష్టో ముష్ట్యా సఖలు వితుదం స్వాం సమనతో సమతనోత్ గలన్మాయే మాయాస్త్వయి కిల జగన్మోహనకరీః భవచక్రజ్యోతిష్కణలవనిపాతేన విదుతే తతో మాయా చక్రే వితత ఘన రోషాంధమనసం గరిష్టాభిర్ముష్టి ప్రహృతిభిర్ విఘ్నంతమసురం స్వపాదాంగుష్ఠేన శ్రవణ పదమూలే నిరవధీః మహాకాయస్సోయంతవ చరణ పాత ప్రమతితః గలద్రక్తో వక్త్రాదపత దృశిభిः శ్లాఘితహతి తదా త్వాముద్ధామ ప్రమదబర విద్యోతి హృదయాః మునీంద్రా సాంద్రాభిస్తుతిభిరునువన్నద్వరతనుం త్వయి త్వచిచ్ఛందో రోమస్వపి కుశగణశ్చక్షుషి ఘృతం చతుర్హోతారోంఘ్రౌ సుగపి వదనే చోదరయిడా గ్రహాజ్యుహాయాంతే పరపురుష కర్ణే చ చమసా విభో సోమో వీర్యం వరద కల దేశేప్యుపసదః మునీంద్రైరిత్యాదిస్తవన ముకరైర్మోదిత మనాః మహీయస్య మూర్త్యా విమలతర కీర్త్యా చ విలసన్ స్వదిష్టం సాంప్రాప్త సుఖ రసవిహారీ మధురిపో నిరుంధ్యారోగం మే సకలమపి వాతాలయపతే इति श्रीमन्नारायणीये हिरण्याक्ष वधवर्णनं नाम त्रयोदशं दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते ओम श्री गुरुभ्यो नमः। अथ श्रीमन्नारायणीयं त्रयोदशं दशकं हिरण्याक्षवधवर्णनम्। हिरण्याक्षं तावत् वरद भवदन्वेषण परं चरन्तं सांवर्ते पयसि निज जङ्घा परिमिते भवद्भक्तो गत्वा कपटपडुदि नारद मुनिः शनैरुचे नन्दन् तनुजमपि निन्दं स्तव बलम् समायावी विष्णुर्हरति भवदीयां वसुमतीं प्रभो कष्टं कष्टं किमितमिति तेनाभिगतितः नदन् क्वासो क्वासाविति समुनिना दर्शितपथः भवन्तं सम्प्राप धरणिधरमुद्यन्तमुदक्कात् अहो आरण्योऽयं मृग इति हसन्तं बहुतरैः दुरुक्तैर्विध्यन्तन् तितिसुतमवज्ञाय भगवन् महीन् दृष्ट्वा दंष्टा शिरसि चकितां स्वेन महसाः पयोदावादाय प्रसभमुदयुङ्क्ता मृधविधौ गदापानौ दैत्ये त्वमपि हि गृहीतोन्नत गतः
नियुद्धेन क्रीडन् घटघटरवोद्घुष्टवियता रणालोकौत्सुक्यान्मिलति सुरसङ्घे द्रुतममुं निरुन्ध्या सन्ध्यातः प्रथममिति धात्रा जगतिषे गदोन्मध्ये तस्मिन् स्तव खलु गदायान्दिति भुवः गदाघाताद् भूमौ झटिति पतिताया महभो मृदुस्मेरास्यस्त्वन्दनुजकुलनिर्मूलनचनं महाचक्रं स्मृत्वा करभुवि दधानोरुरुचिषे ततः शूलं कालप्रतिमरुति प्रतिमरुषि दैत्ये विसृजति त्वयिच्छिन्दत्येन करकलितचक्रप्रहरणात् समारुष्टो मुष्ट्या स खलु वितु दंस्त्वां समतनोत् गलन्माये मायास्त्वयि किल जगन्मोहनकरी भवच्चक्रज्योतिष्कनलवनिपातेन विधुते ततो मायाचक्रे विदत धनरोषान्धमनसं गरिष्ठाभिर्मुष्टिप्रकृतिभिरभिघ्नन्त मसुरं स्वपाताङ्गुष्ठेन श्रवणपदमूले निरवधिः महाकायः सोऽयं तव चरणपाद प्रमथितः गलत्रक्तो वक्त्रात् अपतदृशिभिः श्लाघितः तिः तथा त्वात्मुद्धाम प्रमदभरविद्योतिहृदयाः मुनीन्द्रासान्द्राभिस्तुतिभिरनु वरतनुम् त्वयिच्छन्दो रोमस्वपि गुषगणश्चक्षुषि घृतं चतुर्होतारोऽङ्घ्रो शुगपि वदने चोदरयिडा गृहा जिह्वायान्ते परपुरुषकर्णे कर्णे च चमसाः विभो सोमो वीर्यन् वरद कलदेशेऽप्युपसदः मुनीन्द्रैरित्यातिस्वत तवण मुखरैर्मोदितमणाः महीयस्या मूर्त्या विमलतरकीर्त्या च विलसन् स्वधिष्ण्यं सम्प्राप्तः सुखरसविहारि मधुरिपो निरुन्ध्यारोगं मे सकलमपि वातालयपते इति श्रीमन्नारायणीयं हिरण्याक्षवधवर्णनं त्रयोदशं दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते हरिः ओम् ओम नमो भगवते वासुदेवाय ओम श्री कृष्णाय परब्रह्मणे नमः अथ श्रीमन्नारायणीयं त्रयोदशं दशकं हिरण्याक्षवतवर्णनम् हिरण्याक्षं धावत् भरत भवतन्वेषण परम् समन्तं सामर्थे भयसि निजजङ्गा परिमिते भवद्भक्तो गत्वा कपटपडुतिर्नारदमुनिः शनैरुचेनन्दं तनुजमपि निन्दं स्तव फलम् समायावी विष्णुर्सरति भवति या वसुमतीम् प्रभो कष्टं कष्टं किमितमिति तेनापि कथितः न तन्त्वासौ त्वासा विधि स मुनिना दर्शितपतः भवन्तं सम्प्रापत् धरणितरमुद्यन्तमुदगात् अहो आरण्योऽयं मृग इति हसन्तं बहुतरैः दुरुक्तैर्विद्यन्तं दिति सुतमवज्ञाय भगवन् महीं दृष्ट्वा तं
दष्ट्रा शिरसि चचितां स्वेन महसा भयोधामाधाय प्रसभमुदयुङ्क्तामृतविधौ गताभाणौ दैत्ये त्वमपि हिद्रीहितोन्नत गतः नियुद्धेन किरीटं घटघटरवोत्पुष्टवियता रणो लोकौत्सुक्यान् मिलति सुरसङ्गे धृतममुं निरुन्द्याः सन्त्यादः प्रथममिति तात्राज जगदिषे गतोन्मर्ते तस्मिन् स्तव खलु गधायान्ति भुवः गधाघातात् भूमौ झटिति पतिताय महः भोः मृतुस्मेरास्य स्वन्तनुजकुलनिर्मूलनसनं महाचक्रं स्मृत्वा खरभुवि दधानोरुरुचिषे ततः शूलङ्कालप्रतिमर्षि दैत्ये विसृजति त्वयि चिन्तत्येन करकलितचक्रप्रहरणात् क्षमारुष्टो मुष्ट्या सकलु विद्युतं त्वां समदनो कलन्माये मायास्त्वयि किल जगन्मोहनगरीः पवच्चक्रज्योतिष्गणलवनिपातेन विदुते ततो मायाचक्रे विदधघनरोषान्तमनसम् गरिष्ठाभिर्मुष्टिप्रकृतिभिरभिघ्नन्दमसुरम् स्वबाधाङ्कुष्टेन श्रवणपथमूले निरवधिः महाकायस्तोयं तव चरणपाद प्रमदिजः गलत्रक्तो वक्राधपतत्रिशिपिश्लाकितदतिः तदा त्वामुत्तामप्रमत प्रविद्योतिहृतयाः मुनीन्द्रासान्द्रापि स्तुतिभिरनुवन्नत्वरधनुम् तव चिच्चन्तो रोमस्वभिकुशगणः चक्षुषि कृधम् चतुर्होधाररोङ्घ्रौ श्रुकपिवदनचोदर इढाम् गृहाजिह्वायन्ते परपुरुषकर्णे च समसाः विभो सोमो वीर्यौ वरदकलतेषेऽप्युपसतः मुनीन्द्रैरित्यादिस्तवनमुखरैर्मोदितमनाः मयीयस्यामूर्त्या विमलतरकीर्त्या च विलसन् स्वसिस्तिन्यं सम्प्राप्तः सुकरसविकारी मधुरिभो निरुन्त्यारोगं मे सकलमपि वाधालयपते इति श्रीमन्नारायणीये हिरण्याक्षवदवर्णनं नाम त्रयोदशं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते हरिः ओम् ॐ नमो भगवते वासुदेवाय ॐ श्रीकृष्णाय परब्रह्मणे नमः अथ श्रीमन्नारायणीयं त्रयोदशं दशकं हिरण्याक्षवधवर्णनम् हिरण्याक्षं तावद्वरद भवदन्वेषणपरम् चरन्तं सांवर्ते पयसि निज जङ्घापरिमिते भवद्भक्तो गत्वा कपटपटुधीर्नारदमुनिः शनैरुचे नन्दन् दनुजमपि निन्दं स्तव बलम् समायावी विष्णुर्हरति भवदीया वसुमतीं प्रभो कष्टं कष्टं किमिदमिति तेनाभिगदितः नदन् क्वासौ क्वासाविति समुनिना दर्शितपथः भवन्तं सम्प्रापद्धरणिधरमुद्यन्तमुदकात् अहो आरण्योऽयं
मृग इति हसन्तं बहुतरैः दुरुक्तैर्विध्यन्तं दितिसुतमवज्ञाय भगवन् महीन् दृष्ट्वा दंष्ट्रा शिरसि चकितां स्वेन महसा पयोधावाधाय प्रसभमुदयुङ्क्ता मृधविधौ गदापाणौ दैत्ये त्वमपि हि गृहीतोन्नतगदः नियुद्धेन क्रीडन् घटघटरवोद्घुष्टवियता रणालोकौत्सुक्यान् मिलति सुरसङ्घे धृतममुम् निरुन्ध्या सन्ध्यातः प्रथममिति धात्रा जगदिशे गदोन्मर्दे तस्मिन् तव खलु गदायान् दिथिभुवः गदागाथाद् भूमौ झटिति पतितायामहः भोः मृदुस्मेरास्य स्पन्दनुजकुलनिर्मूलनचणम् महाचक्रं स्मृत्वा करभुवि दधानोरुरुचिषे ततः शूलङ्कालप्रतिमरुषि दैत्ये विसृजति त्वयिच्छिन्दत्येन करकलितचक्रप्रहरणात् समारुष्टो मुष्ट्या स खलु वितुदं स्वां समतनोत् गलन्माये माया स्वयि किल जगन्मोहनकरीः भवच्चक्रज्योतिष्कणलवनिपातेन विधुते ततो माया चक्रे विततघनरोषान्धमनसं गरिष्ठाभिर्मुष्टिप्रहृतिभिरभिघ्नन्तमसुरम् स्वपादाङ्गुष्ठेन श्रवणपदमूले निरवधिः महाकायः सोऽयं तव चरणपातप्रमथितः गलद्रक्तो वक्त्रादपथदृशिभिः श्लाघितहतिः तदा त्वामुद्धाम प्रमदभरविद्योतिहृदयाः मुनीन्द्रासान्द्राभिस्तुतिभिरनुवन्नध्वरतनुम् त्वचिच्छन्दो रोमा स्वपि कुशगणश्चक्षुषि घृतम् चतुर्होतारोऽघ्रौ सृगपि वदने चोदरयिडा ग्रहाजिह्वायान्ते परपुरुषकर्णे च चमसाः विभो सोमो वीर्यौ वरदगलदेशेऽप्युपसदः मुनीन्द्रैरित्यादिस्तवनमुखरैर्मोदितमनाः महीयस्यामूर्त्या विमलतरकीर्त्या च विलसन् स्वधिष्ण्यं सम्प्राप्तः सुखरसविहारी मधुरिपो निरुन्ध्यारोगं ने सकलमपि वातालयपते इति श्रीमन्नारायणीये हिरण्याक्षवधवर्णनं नाम त्रयोदशं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते ॐ श्री गुरुभ्यो नमः। ॐ नमो भगवते वासुदेवाय। ॐ श्री कृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयं त्रयोदशं दशकं हिरण्याक्षवधवर्णनम्। हिरण्याक्षं तावद्वरदभवदन्वेषणपरं चरन्तं सावर्ते पयसि निजजङ्घापरिमिते भवद्भक्तो गत्वा कपटपटुधीर्नारदमुनिः
शनैरुचे नन्दन् दनुजमपि निन्दं स्तव बलम् समायावी विष्णुर्हरति भवदीया वसुमतीम् प्रभो कष्टं कष्टं किमिदमिति तेनाभिगदितः नदन् क्वासौ क्वासाविति स मुनिना दर्शितपथः भवन्तं सम्प्रापद्धरणिधरमुद्यन्तमुदकात् अहो आरण्योऽयं मृग इति हसन्तं बहुतरैः दुरुक्तैर्विध्यन्तं दितिसुतमवज्ञाय भगवन् महीं दृष्ट्वा दंष्ट्रा शिरसि चकितां स्वेन महसा पयोधावाधाय प्रसभमुदयुक्ता मृधविधौ गदापाणौ दैत्ये त्वमपि हि गृहीतो नतगदः नियुद्धेन क्रीडन् घटघटरवोद्भुष्टवियता रणालोकौत्सुक्यान् मिलति सुरसङ्घे द्रुतममुम् निरुन्ध्या सन्ध्यातः प्रथममिति धात्रा जगदिशे गदोन्मर्दे तस्मिंस्तव खलु गदायान्दिति भुवः गदाघाताद् भूमौ झटिति पतितायामहः भोः मृदुस्मेरास्यस्त्वन्दनुजकुलनिर्मूलनचणम् महाचक्रं स्मृत्वा करभुवि दधानोरुरुचिषे ततः शूलं कालप्रतिमऋषिदैत्ये विसृजति त्वयिच्छिन्दत्येन करकलितचक्रप्रहरणात् समारुष्टो मुष्ट्या स खलु वितुदं स्वां समतनोत् गलन्माये मायास्त्वयि किल जगन्मोहनकरीः भवच्चक्रज्योतिष्कणलवनिपातेन विधुते ततो मायाचक्रे विततघनरोषान्धमनसम् गरिष्ठाभिर्मुष्टिप्रहृतिभिरभिघ्नन्तमसुरम् स्वपादाङ्गुष्ठेन श्रवणपदमूले निरवधिः महाकायः सोऽयं तव चरणपातप्रमथितः गलद्रक्तो वक्त्रादपतदृशिभिः श्लाघितहतिः तदा त्वामुद्दामप्रमदभरविद्योतिहृदयाः मुनीन्द्रासान्द्राभिस्तुतिभिरनुवन्नध्वरतनुम् स्वचिच्छन्दो रोमस्वपि कुशगणश्चक्षुषि घृतम् चतुर्होतारोङ्घ्रौ सृगपि वदने चोदर इडा ग्रहा जिह्वायान्ते परपुरुषकर्णे च चमसाः विभो सोमो वीर्यौ वरदगलदेशेऽप्युपसदः मुनीन्द्रैरित्यादिस्तवनमुखरैर्मोदितमनाः महीयस्या मूर्त्या विमलतरकीर्त्या च विलसन् स्वधिष्ण्यं सम्प्राप्तः सुखरसविहारी मधुरिपो निरुन्ध्यारोगं मे सकलमपि वातालयपते इति श्रीमन्नारायणीये हिरण्याक्षवधवर्णनं नाम त्रयोदशं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते। ॐ श्री गुरुभ्यो नमः हरिः ॐ नमो भगवते वासुदेवाय ॐ श्रीकृष्णाय परब्रह्मणे नमः अथ श्रीमन्नारायणीयम्
त्रयोदशं दशकम् हिरण्याक्षवदवर्णनम् तावद्वरद भवदन्वेषणपरम् चरन्तं सांवर्ते पयसि निजजङ्घा परिमिते भवद्भक्तो गत्वा नारदमुनिः शनैरुचे नन्दन् दनुजमपि निन्दन्स्तव बलम् समायावी विष्णु हरति भवतीया वसुमतीं प्रभो कष्टं किमिदमिति तेनाभिगदितः नदन् क्वासौ क्वासा विति समुनिना दर्शितपतः भवन्तं साम्प्रापद्धरणिधरमुद्यन्त मुदकात् अहो आरण्योऽयं मृग इति हसन्तं बहुतरैः विद्यन्तं दितिसुतमवज्ञाय भगवन् महीं दृष्ट्वा दंश्रा शिरसि चकितां स्वेन महसा पयोधावाधाय प्रसभमुदयुङ्क्ता मृधविधौ गदापाणौ दैत्ये त्वमपि हि गृहीतोन्नतगदः नियुद्धेन क्रीडन् घट रवोद्घुष्टवियता रणालोकौत्सुक्यान् मिलति सुरसङ्घे द्रुतममुम् नियुध्या सन्ध्यातः प्रथममिति धात्रा जगदिशे गदोन्मर्दे तस्मिन् स्तव खलु गदायां दितिभुवः गदाघाताद् भूमौ झटिति परितायां हहवोः मृदुस्मेरायस्त्वन्दनुज कुलनिर्मूलनचणं महाचक्रं स्मृत्वा करभुवि दधानोरुरुचिषे ततः शूलङ्कालप्रतिमऋषि दैत्ये विसृजति त्वयिच्छिन्दत्येन करकलितचक्रप्रहरणात् समारुष्टो मुष्ट्या स खलु विदुदं स्वां समतनोत् गलन्माये माया त्वयि किल जगन्ना मोहनकरीः भवच्चक्रज्योतिष्कणलवनिपातेन विधुते ततो मायाचक्रे विततघनरोषान् धमनसम् गरिष्ठाभिर्मुष्टिप्रहृतिभिरभिघ्नन् तमसुरम् स्वपादाङ्गुष्ठेन श्रवणपदमूले निरवधीः महाकायः सोऽयं तव चरणपातप्रमथितः गलद्रक्तो वक्त्रादपतदृशिभिः श्लाघित हतिः तदा त्वामुद्दाम प्रमथबरविद्योतिहृदयाः स्तुतिभिरनुवन्नध्वरतनुम् त्वयिच्छन्दो रोमस्वपि कुशगणचक्षुषी घृतम् चतुर्होतारोऽघ्रौ सृगपि वदने चोदरयिडा ग्रहाजिह्वायान्ते परपुरुषकर्णेन चमसाः विभो सोमो वीर्यं वरदगलदेशेऽप्युपसदः मुनीन्द्रैरित्यादिस्तवनमुखरैर्मोदितमनाः महीयस्या मूर्त्या विमलतरकीर्त्या च विलसन् स्वधिष्ण्यं सम्प्राप्तः सुकरसविहारी मधुरिपो निरुन्ध्यारोगं मे सकलमपि वातालयपते इति श्रीमन्नारायणीये हिरण्याक्षवदवर्णनं नाम त्रयोदशं दशकं समाप्तम्
नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते ॐ श्री गुरुभ्यो नमः ॐ नमो भगवते वासुदेवाय ॐ श्री कृष्णाय परब्रह्मणे नमः अथ श्रीमन्नारायणीयं त्रयोदशं दशकं हिरण्याक्षवधवर्णनम् हिरण्याक्षन्तावद्वरद भवदन्वेषणपरं चरन्तं सांवर्ते पयसि निजजङ्घा परिमिते भवद्भक्तो गत्वा कपटपटुधिर्नारदमुनिः शनैरुचे नन्दन् दनुजमपि निन्दं स्तव बलम् समायावी विष्णुर्हरति भवदीयां वसुमती प्रभो कष्टं कष्टं किमिदमिति तेनाभिगदितः नदन् क्वासौ क्वासा वितिसमुनिना दर्शितपथः भवन्तं सम्प्रात्पद्धरणिधरमुद्यन्तमुदकान् अहो आरण्योऽयं मृगहिति हसन्तं बहुतरैः दुरुक्तैर्विध्यन्तं दितिसुतमवज्ञाय भगवन् महीं दृष्ट्वा दंष्ट्रा शिरसि चकितां स्वेन महसा पयोधावाधाय प्रसभमुदयन्तामृतविधौ गदापाणौ दैत्ये त्वमपि हि गृहीतोन्नतगदः नियुद्धेन क्रीडन् घटघटरवोद्गुष्टवियता रणालोकौत्सुक्यान् मिलति सुरसङ्घे द्रुतममुं निरुन्ध्या सन्ध्यातः प्रथममिति दात्रा जगदिशे गदोन्मर्दे तस्मिन् तव खलु गदायाङ्दिति भुवः गदाघाताद् भौमौ झटिति पतितायामहः भोः मृदुस्मेरास्यस्त्वं दनुजकुलनिर्मूलनचणं महाचक्रं स्मृत्वा करभुवि दधानोरुरुचिषे ततः शूलङ्कालप्रतिमऋषि दैत्ये विसृजति त्वयिच्छिन्दत्येन करकलितचक्रप्रहरणात् समारुष्टो मुष्ट्या स खलु वितुदं त्वां समनत्नोत् गलन्माये मायास्त्वयि किल जगन्मोहनकरीः भवच्चक्रज्योतिष्कणलवनिपातेन विधुते ततो मायाचक्रे विततघनरोषान्धमनसं गरिष्ठाभिर्मुष्टि प्रभृतिभिरभिघ्नन्तमसुरं स्वपादाङ्गुष्ठेन श्रवणपदमूले निरवधिः महाकायः सोऽयं तव चरणपातप्रमथितः गलद्रक्तो वक्त्रा दपतदृशिभिश्लाघितहतिः तदा त्वामुद्दामप्रमथभरविद्योतिहृदया मुनीन्द्रासान्द्राभिः स्तुतिभिरनुवन्नध्वरतनुम् त्वचिच्छन्दो रोमस्वपि कुशलगणश्चक्षुषि घृतं चतुर्होतारोङ्घ्रौ सृगपि वदने चोदरइडा ग्रहा जिह्वायान्ते परपुरुषकर्णे च चमसा विभो सोमो वीर्यं वरदगलदेशेऽप्युपसदः मुनीन्द्रैरित्यादिस्तवनमुखरैर्मोदितमना महीयस्या मूर्त्या विमलतरकीर्त्या च विलसन् स्वदिष्ण्यं सम्प्राप्तः सुखरसविहारि मधुरिपः निरुन्द्यारोगं मे सकलमपि वातालयपते इति श्रीमन्नारायणीये हिरण्याक्षवधवर्णनं नाम त्रयोदशं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते
ओम श्री गुरुभ्यो नमः। ओम श्री परमात्मने नमः। ओम श्री कृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयं त्रयोदशं दशकं हिरण्याक्षवधवर्णनम्। हिरण्याक्षं तावद्वरदभवदन्वेषणपरं चरन्तं सांवर्ते पयसि निजजङ्घापरिमिते भवद्भक्तो गत्वा कपटपटुधीर्नारदमुनिः जनैरुषे नन्दन् धनुजमपि निन्दं स्तव बलम् समायावी विष्णुर्हरति भवदीयां वसुमतिं प्रभो कष्टं कष्टं किमिदमिति तेनाभिगदितः नदं क्वासौ क्वासाविति समुनिना दर्शितपथः भवं तं सम्प्रापद् धरणिधरमुद्यन्तमुदकात् अहो आरण्योऽयं मृगहिति हसन्तं बहुतरैः दुरुक्तैर्विद्यन्तन्दिति सुतमवज्ञाय भगवन् महीन्द्रुष्ट्वा दंष्ट्रा शिरसि चकितां स्वेन महसा पयोधावाधाय रसवमुदयुङ्क्तामृतविधौ गदापाणौ दैत्ये त्वमपि हि गृहीतो न तगदः नियुद्धेन क्रीडन् घटघटरवोद्धृष्टवियता रणालोकसुख्यान्मीलति सुरसङ्गे द्रुतममुं निरुन्ध्या सन्ध्यातः व्रतमिति धात्रा जगदिशे गदोर्मध्ये तस्मिस्तव खलु गदायन्दितुभुवः गदाघातद्भूमौ झटिति पतितायामहभोः मृदुस्मेरास्यस्त्वं धनुजकुलनिर्मूलनचनं महाचक्रं स्मृत्वा करभुवि ददानोरुचिषे ततः शूलन्कालप्रतिमऋषि दैत्ये विसृजति त्वयि चन्दत्येन करकलितचक्रप्रहरणात् समारुष्टो मुष्ट्या स खलु विदुदं स्वां समतनोत् गलन्माये माया त्वयि किल जगन्मोहनकरी भवच्चक्रज्योतिष्कणलवनिपातेन विधुते ततो माया चक्रे विततगणरोषान्दमनसम् गरिष्ठाभिर्मुष्टिप्रवृत्तिभिरभिघ्नन्तमसुरं स्वपादागुष्टेन श्रवणपदमूले निरवधिः महाकाय सोऽयं तव चरणपादप्रमथितः गलद्रक्तो वक्त्रादपतदृशिभिश्लाघितहतिः तदा त्वामुद्दामप्रमदभरविद्योतिरुदयाः मुनीन्द्रासान्द्राभिस्तुतिभिरनुवन् वन्नध्वरतनुम् त्वचि चन्दो रोमस्वपि कुशगणशक्षुचिघृतं चतुर्होतारोग्रौ सृगपि वदने चोदरैडा ग्रहाजिह्वायां ते परपुरुषः कर्णे च चमसाः विभो सोमो वीर्यौ वरदगलदेशेऽप्युपसदः मुनीन्द्रैरित्यादिस्तवनमुखरैर्मूर्धितमनाः महीयस्या मूर्त्या विमलतरकीर्त्या च विलसन् त्वदिष्ण्यं सम्प्राप्तः सुकरसविहारी मधुरिपो निरुन्ध्यारोगं मे सकलमपि वातालयपते इति श्रीमन्नारायणीयं हिरण्याक्षवधवर्णनं नाम त्रयोदशं दशकं समाप्तम्।
नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते ॐ ॐ नमो भगवते वासुदेवाय श्रीकृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयं त्रयोदशं दशकं हिरण्याक्षवदवर्णनम्। हिरण्याक्षं तावत् वरद भवदन्वेषणपरं चरन्तं सावर्ते पयसि निजजङ्गा परिमिते। भवद्भक्तो गत्वा कपटपटुधीर्नारदमुनिः शनैरुचे नन्दन् दनुजमपि निन्दंस्तव बलम्। समायावी विष्णुर्हरति भवदीयां वसुमतीं प्रभो कष्टं कष्टं किमिदमिति तेनाभिगतिदः। नदन् क्वासौ क्वासाविति स मुनिना दर्शितपतः भवन्तं सम्प्रापत् धरणिधर मुद्यन्तमुदकात्। अहो आरण्योऽयं मृग इति हसन्तं बहुतरैः दुरुक्तैर्विद्यन्तं दितिसुतमवज्ञाय भगवन्। महीं दृष्ट्वा द्रष्ट्रा शिरसि चकितां स्वेन महसा पयोधावाधाय प्रसभमुदयुक्ता मृधविधौ। गदापाणौ दैत्ये त्वमपि हि गृहीतोन्नतगदः नियुद्धेन क्रीडन् घटघटरवोद्गुष्टवियता। रणालोकौत्सुक्यान्मिलति सुरसङ्गे धृतममुं निरुन्ध्या सन्ध्यातः प्रमथमिति धात्रा जगदिषे। गदोन्मर्दे तस्मिन् तव खलु गदायान्दिति भुवः गदाघातात् भूमौ झटिति पतितायां महः भोः। मृदुस्मेरायस्त्वं तनुजकुल निर्मूलनचनं महाचक्रं स्मृत्वा करभुवि ददानोरुचिषे। ततः शूलङ्कालः प्रतिमऋषि दैत्ये विसृजति त्वयिच्छिन्दत्येन करकलितचक्रप्रहरणात्। समारुष्टौ मुष्ट्या स खलु विदुस्तं समतनोत् गलन्माये माया त्वयि किल जगन्मोहनकरीः। भवच्चक्रज्योतिष्कवणफले वनिता वनिपातेन विदुते ततो माया चक्रे विदुतगणरोषान्दमनसम्। गरिष्ठाभिर्मुष्टि प्रहृतिभिरभिघ्नन्तमसुरं स्वपादाङ्गुष्ठेन श्रवणपदमूले निरवधिः। महाकाय सोऽयन्तव चरणपातप्रमथितः गलद्रक्तो वक्त्रात् दपतदृशिभिः श्लाघितहतिः। तदा त्वामुद्धाम प्रमदभरविद्योति हृदयाः मुनीन्द्रासान्द्राभिः स्तुतिभिरनुवन्नध्वरतनुम्। त्वचिच्छन्दोरोमस्वपि कुशगणश्चक्षुषि धृतं चतुर्ह्योतारोग्रौ सृगपि वदने चोदरयिडा। ग्रहाजिह्वायान्ते परपुरुषकर्णे च चमसाः विभो सोमो वीर्यौ वरदगलदेशेऽप्युपसदः। मुनीन्द्रैरित्यादि तव न मुखरैर्मूर्धित मनाः महीयस्या मूर्त्या विमलतरकीर्त्या च विलसन्। स्वदिष्ण्यं सम्प्राप्तः सुखरसविहारी मधुरिपो निरुन्ध्यारोगं मे सकलमपि वातालयपते। इति श्रीमन्नारायणीये हिरण्याक्षवदवर्णनं नाम त्रयोदशं दशकं समाप्तम्।
नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते ॐ श्री गुरुभ्यो नमः। ॐ नमो भगवते वासुदेवाय। ॐ श्री कृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयं त्रयोदशं दशकं हिरण्याक्षवतवर्णनम्। हिरण्याक्षं तावत् वरद भवदन्वेषणपरम् चरन्तं संवर्ते पयसि निजजङ्का परिमिते भगवद्भक्तो गत्वा कपटपटुत पडुधीर्नारदमुनिः शनैरुचे नन्दन् तनुजमपि निदं स्तव बलम् समायावे विष्णुर्हरति भवदीया वसुमती प्रभो कष्टं किमिदमिति तेन गदितः नदन् वासौ विधिसमुनिना दर्शितपतः भवन्तं सम्प्रापत् धरणिधर मुद्यन्तमुदगात् अहो आरण्योऽयं मृग इति हसन्तं बहुतरैः दुरुक्तैः विद्यन्तन् दितिसुतमवन्याय भगवन् महीं दृष्ट्वा दंष्ट्रा शिरसि चकिता स्वेन महसा पयोवादाय प्रसवमुदयुं युक्ता मृदविधौ गदापाणौ दैत्ये त्वमपि हि गृहीतोन्नतगदा विद्युद्येन क्रीडन् कटकटरवोद्दुष्टवियदा रणालोकौत्सुक्यान्मिलति सुरङ्गे धृतमम् निरुन्ध्यात् प्रथममिदितारा जगर्षिषे गदोन्मर्ते तस्मिन् तव खलु गदायादिति भुवः गदागाधात् भूमौ झटिति पतियामहभो मृदुस्मेरास्यस्त्वन्दनुजकुलनिर्मूलनचनम् महाचक्रं स्मृत्वा करबुधतानुरुचिषे ततः शूलकालप्रतिमऋषि दैत्ये विसृजति त्वयि चिन्तयेन करकलितचक्रप्रहरणात् समारुष्टो मुष्ट्या सकलु वितुदंस्त्वां समदनोत् खलन्माये मायास्त्वयि किल जगन्मोहनकरीः भवच्चक्रज्योतिष्कणलवनिभेतन विदुते तथो माया चक्रे वितत घनरोषान्तमनसम् गरिष्ठाभिर्मुष्टि प्रकृतिभिरभिनन्दमसुरम् स्वबाधानपुष्टेन श्रवणपदमूले निरवधिः महाकाय सोऽयं तव चरणपाता प्रमथितः गलद्रक्तो वक्त्राद पदतरुषु विश्लाघितहतिः तदा त्वामुद्धाम प्रमदभर विद्योतिहृदयाः मुनीन्द्रासानन्द्राभिस्तुतिभिरनु मन्नद्वरदनु तव चिच्छन्दो रोमास्वभिषुगुषगणचक्षुभिरुदघृतम् चतुर्होतारो घरौ
कव्यविवदने वदने चोदरे क्रीडाः ग्रहा जिह्वायन्ते परपुरुषकर्णे च समसाः विभो सोमो वीर्यो परदगलते शेद्युपसदः मुनीन्द्रैरित्यादिस्तवनमुखरैर्मोदितमनाः वैश्यामूर्त्या विमलधरकीर्त्या च विलसन् स्वधिष्ण्यं सम्प्राप्त सुकरसविहारि मधुरिपो निरुद्यारोगं मे सकलमपि वादालयपते इति श्रीमन्नारायणीये हिरण्याक्ष वतवर्णनं नाम त्रयोदशं दशकं समाप्तम् नारायणाखिल गुरु भगवन् नमस्ते नारायणाखिल गुरु भगवन् नमस्ते ॐ श्रीगुरुभ्यो नमः हरिः ॐ ॐ नमो भगवते वासुदेवाय ॐ श्रीकृष्णाय परब्रह्मणे नमः अथ श्रीमन्नारायणीयं त्रयोदशं दशकं हिरण्याक्षवधवर्णनम् हिरण्याक्षं तावत् वरदभवदन्वेषणपरम् चरन्तं सांवर्ते पयसि निजजङ्घा परिमिते भवद्भक्तो गत्वा कपटपटुधीर्नारदमुनिः शनैरुचे नन्दन् दनुजमपि निन्दं स्तव बलम् समायावी विष्णुर्हरति भवतीयां वसुमतीं प्रभो कष्टं कष्टं किमिदमिति तेनाभिगदितः नदन् क्वासौ क्वासाविधि समुनिना दर्शितपथो भवन्तं सम्प्रापत् धरणिधरमुद्यन्तमुदकात् अहो आरण्योऽयं मृगैति हसन्तं बहुतरैः दुरुक्तैर्विध्यन्तं दितिसुतमवज्ञाय भगवन् महीन् दृष्ट्वा दंष्ट्वा शिरसि चकितां स्वेन महसा पयोधावाधाय प्रसभमुदयुङ्क्तां रुधविधौ गदापानौ दैत्ये त्वमपि हि गृहीतोन्नतगतः नियुद्धेन क्रीडन् खटखटरवोद्धुष्टवियताम् रणालोकौत्सुक्यान् मिलति सुरसङ्घे द्रुतममुम् निरुन्ध्या सन्ध्यातः प्रथममिति धात्रा जगदिशे गदोन्मर्ते तस्मिन् स्तव खलु गदायां तिथिभुवः गदाघातात् भूमौ झटिति पतितायामहह भोः ऋतुस्मेरास्यस्त्वं दनुजकुलनिर्मूलनचणं महाचक्रं स्मृत्वा करभुवि दधानोरुरुचिषे ततः शूलङ्कालप्रतिमरुषि दैत्ये विसृजति त्वयुच्छिन्दत्येतत् करकलितचक्रप्रहरणात् समारुष्टो मुष्ट्वा स खलु वितुदं स्वां समतनोत् गलन्माये मायास्त्वयि किल जगन्मोहनकरीः भवच्चक्रज्योतिष्कणलवनिपातेन विधुते ततो मायाचक्रे विततघनरोषान्धमनसम् गरिष्ठाभिर्मुष्टिप्रहृतिभिरभिघ्नन्तमसुरम् स्वपादाङ्गुष्ठेन श्रवणपदमूले निरवधि महाकाय सोऽयं तव चरणपातप्रमथितः
गलद्रक्तो वक्रादपतदृशिभिः श्लाघितहतिः तदा त्वामुद्दामप्रमदभरनिर्विद्योतिहृदया मुनीन्द्रासान्द्राभिस्तुतिभिरनुवन्नध्वरतनुम् त्वचिच्छन्दो रोमस्वपि कुशगुणश्चक्षुषि कृतम् चतुर्होतारोङ्घ्रं सृगपि वदने चोदरयिडा ग्रहाजिह्वायान्ति परमपुरुषकर्णी च चमसा विभो सोमो वीर्यं वरदगलदेशेऽप्युपसदः मुनीन्द्रैरित्यादिस्तवनमुखरैर्मोदितमनाः मयि यस्यां मूर्त्यां विमलतरकीर्त्या च विलसन् स्वधिष्ण्यं सम्प्राप्तः सुकरसविहारी मधुरिपो निरुन्ध्यारोगं मे सकलमपि वातालयपते इति श्रीमन्नारायणीये हिरण्याक्षवधवर्णनं नामां त्रयोदशं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते ॐ श्री गुरुभ्यो नमः हरिः ॐ नमो भगवते वासुदेवाय ॐ श्रीकृष्णाय परब्रह्मणे नमः अथ श्रीमन्नारायणीयं त्रयोदशं दशकं हिरण्याक्षवदवर्णनम् हिरण्याक्षं तावद् वरदभवदन्वेषणपरं चरन्दं साम्वर्ते वयसि निजसङ्घा परिमिते भवद्भक्तो गत्वा कपटपडुधि नारदमुनिः शनैरुचे नन्दन् तनुजमविनिन्दं स्तव फलम् समायावी विष्णुर्हरति भवति यावसुमदीः प्रभो कष्टं किमिदमिति तेनाभिगदितः नदं क्वासौ क्वासा विधिसमुनिना तष्टिदपदः भवन्तं सम्प्रापत् धरणिधरमुद्यन्तमुदगात् अहो आरण्योऽयं मृगैरिह सन्दं बहुतरैः दुरुक्तैर्विध्यन्तम् दिदिशुदमवज्ञाय भगवन् महीन् दृष्ट्वा दंष्ट्रा शिरसि सकितां स्तेन महसा पयोधावाधाय रसभमुदयुङ्क्ता मृदविदौ गदाबाणौ दैत्ये त्वमभिः गृहीतोन्नदगदः नियुद्धेन क्रीडन् गडगडरवोत्पुष्टवियता रणालो कौसुक्यान् मिलति सुरसङ्गे धृतममुं निरुन्ध्या सन्ध्याद प्रथममिति गात्रा जगदिशे गधोन्मध्ये तस्मिन् तव खलु कथायां दिदिभुवः गदाघाताद् भूमौ झटिति पतिताया महगभोः मृदुस्मेरास्यस्त्वन् तनुजकुलनिर्मूलनचणं महाचक्रं स्मृत्वा करभुवि तदा नोरुचिषे तदक्षीलङ्काल प्रतिमऋषि दैत्ये विसृजति त्वयि चिद्दर्येण करकलितचक्रप्रहरणात् समारुष्टो मुष्ट्या सकलु विदुदंस्त्वां समदनोत् गलन्माये मायास् त्वयि किल जगन्मोहनकरीः भवच्चक्रज्योतिष्कणलवणिपादेन विधुते ततो मायाचक्रे विदध घनरोषान्धमनसं करिष्वाभिर्मुष्टि प्रहृतिभिरविघ्नन्तमसुरम् स्वबाधाङ्कुष्टेन श्रवणपदमूलेन निरवधिः
महाकायः सोऽयं तव चरणपादप्रमदिदोः क्लत्रक्तो वक्त्रात् अपददृशिभिः श्लाघितहदिः तदा त्वामुद्धाम प्रमदभरविद्योदिहृदयाः उणीन्द्रासान्द्राभिः उदिबिभिरनुवन्द नत्वरदनुम् सचित्सन्दोरोम सबिकुशगणः चक्षुषिकृतं चतुर्होदारोङ्घ्रौ सृगभिवदने चोदरयिडा ग्रहाजिह्वायान्ते परपुरुषकर्णे च समसाः विभो सोमो वीर्यौ वरदगलदेशेऽप्युपसदः उणीन्द्रैरित्यादिस्तवनमुगरैर्मोदितमनाः महीयस्या मूर्त्या विमलतरकीर्त्या च विलसन् स्वधिष्ण्यं सम्प्राप्तः सुकरसविहारी मधुरिपो निरन्द्यारोहं मे सकलमभिवादालयपदे इति श्रीमन्नारायणीये हिरण्याक्षवदवर्णनं नाम त्रयोदशं दशकं समाप्तम् नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते। ओम श्री गुरुभ्यो नमः। ओम श्री कृष्णाय परब्रह्मणे नमः। ओम नमो भगवते वासुदेवाय। अथ श्रीमन्नारायणीयं त्रयोदशं दशकं हिरण्याक्षवतवर्णनम्। हिरण्याक्षं तावत् वरद भवदन्वेषणपरं चरन्तं सावत्ते पयसि निजजङ्घा परिमिते भवद्भक्तो गत्वा कपटपडुधी नारदमुनिः शनैरुचे नन्दन् तनुजमभिनिन्दं स्तव बलम् समायावी विष्णु हरति भवदीया वसुमतीं प्रभो कष्टं कष्टं किमिदमिति नितेनाभिगदितः नधन् क्वासौ क्वासा विदिसमुनि नादर्शितपदः भवन्तं सम्प्रापद्धरणिधरमुद्यन्तमुदकात् अहो आरण्योऽयं मृग इति हसन्तं बहुतरैः दुरुक्तैर्विध्यन्तन् तिदिसुतमवज्ञाय भगवन् महीन् दृष्ट्वा दंश्रां शिरसि चकितां स्वेन मगसा पयोधावाधाय प्रसभमुदयुङ्क्तामृतविदौ गता बाणौ दैत्ये त्वमभिगृहीतो नतगतः नियुद्धेन क्रीडन् घटघटरवोत्कुष्ठ वियता रणालोकौ सुख्यान् मिलति सुरसङ्घे धृतममुं निरुन्त्या सन्ध्याद प्रथममिति धात्रा जगदिषे गतोन्मर्धे तस्मिन् स्तव खलु कथायान्तिति भुवः गदाघातात् भूमौ झटिति पतितायामगः भोः मृदस्मेरास्यस्त्वं तनुजकुलनिर्मूलनचरणं महाचक्रं स्मृत्वा करभुवि तथानु रुरुचिषे तदशूलङ्कालप्रतिमऋषि दैत्ये विसृजति त्वयि चिन्धन् येन करकलितचक्रप्रकरणात् समारुष्टोष्ट्यां सकलु विदुधं स्वां समतनोत् गलन्माये माया स्वयि किल जगन्मोहनगरीः भवच्चक्रज्योतिष्कणलवनिपातेन विदुते ततो माया चक्रे
विततगणरोषान्धमनसं गरिष्ठाभिर्मुष्टिप्रकृतिभिर्विघ्नन्दमसुरं स्वपादाङ्कुष्ठेन श्रवणपदमूले निरवधिः महाकाय सोऽयं तव चरणपादं प्रति प्रमथितः कलत्रक्तो वक्त्रा अपददर्शिभिः श्लाघितदिः तदा त्वामुद्धाम प्रमदपरविद्योदिहृदयाः मुनीन्द्रा सान्ध्राभे स्तुतभिरनु वन्दन् वरतनुम् त्वचिच्छन्धो रोम स्वभिकुशगणचक्षुकृतं चतुर्होधारोऽङ्ग्रौ सृकभिवदने चोदर इडा ग्रहाजिह्वायान्ते परपुरुषकर्णेन च समसाः विभो सोमो वीर्यं वरदकलदे चेप्युपसदः मुनीन्द्रैरिध्यादिस्तवनमुखरैर्मोदितमनाः महीयस्या मूर्त्या विमलतरकीर्त्या च विलसन् स्वधिष्ण्यं सम्प्राप्तः सुकरसिक विकारी मधुरिपो निरुन्ध्यारोगं मे सकलमपि वातालयपते इति श्रीमन्नारायणीये हिरण्याक्षवतवर्णनं नाम त्रयोदशं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते। ॐ श्री गुरुभ्यो नमः हरिः ॐ ॐ नमो भगवते वासुदेवाय ॐ श्रीकृष्णाय परब्रह्मणे नमः अथ श्रीमन्नारायणीयं त्रयोदशं दशकं हिरण्याक्षवधवर्णनम् हिरण्याक्षन्तावद्वरद भवदन्वेषणपरं चरन्तं सांवर्ते पयसि निजजङ्घा परिमिते भवद्भक्तो गत्वा कपटपटधीर्नारदमुनिः शनैरुचे नन्दन् दनुजमपि निन्दं स्तव बलम् समायावी विष्णुर्हरति भवदीया वसुमती प्रभो कष्टं कष्टं किमिदमिति तेनाभिगदितः नदन् क्वासौ क्वासाविति स मुनिना दर्शितपतः भवन्तं सम्प्रापद्धरणिधरमुद्यन्तमुदकात् अहो आरण्योऽयं मृग इति हसन्तं बहुतरैः दुरुक्तैर्विध्यन्तन्दिति सुतमवज्ञाय भगवन् महीं दृष्ट्वा दंष्ट्रा शिरसि चकितां स्वेन महसा पयोधावाथाय प्रसभमुदयुङ्क्ता मृदविधौ गदापाणौ दैत्ये त्वमपि गृहीतो नतगदः नियुद्धेन क्रीडन् घटघटरवोद्घुष्टवियता रणालोकौ सुक्त्यान्मिलति सुरसङ्ख्ये द्रुतममुं निरुन्ध्यासन्ध्यातः प्रथममिति धात्रा जगदिशे गदोन्मर्दे तस्मिंस्तव खयुमगदायान्दिति भुवः गदाघातात् भूमौ झटिति पतितायामहः भोः मृदुस्मेरास्यस्त्वन्दनुजकुलनिर्मूलनचणं महाचक्रं स्मृत्वा करभुवि दधानोरुरुचिषे ततः शूलङ्कालप्रतिमऋषिदैते विसृजति त्वयिच्छिन्दत्येन करकलितचक्रप्रहरणात्
समारुष्टो मुष्ट्या स खलु विदुदं त्वां समतनोत् गलन्माये मायास्त्वयि किल जगन्मोहनकरीः भवच्चक्रज्योतिष्कणलवनिपातेन विधुते ततो मायाचक्रे विततघनरोषान्थमनसं गरिष्ठाभिर्मुष्टे प्रहृतिभिरभिघ्नन्तमसुरं स्वपादाङ्गुष्ठेन श्रवणपदमूले निरवधिः महाकायः सोऽयं तव चरणपातप्रमथितः गलद्रक्तो वक्त्रादपतदृशिभिः श्लाघितगतिः तदा त्वामुद्दामप्रमदभरविद्योतिहृदयाः मुनीन्द्राः स्तुतिभिरनुवन्नध्वरतनुम् त्वचिच्छन्दो रोमस्वपि कुशगणश्चक्षुषि कृतं चतुर्होतारोघ्रौ सृगपि वदने चोदरैडा ग्रहा जिह्वायान्ते परपुरुषकर्णे च चमसाः विभो सोमो वीर्यौ वरदगलदेशे विभो सोमो वीर्यौ वरदगलदेशेऽप्युपसदः मुनीन्द्रैरित्यादिस्तवनमुखरैर्मोदितमनाः महीयस्या मूर्ते विमलतरकीर्त्या च विलसन् स्वधिष्ण्यं सम्प्राप्तः सुखरसविहारी मथुरिपो निरुन्ध्यारोगं मे सकलमपि वातालयपते इति श्रीमन्नारायणीये हिरण्याक्षवधवर्णनं नाम त्रयोदशं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते हरिः ओम् श्रीगुरुभ्यो नमः ॐ नमो भगवते वासुदेवाय ॐ श्रीकृष्णाय परब्रह्मणे नमः अथ श्रीमन्नारायणीयं त्रयोदशं दशकं हिरण्याक्षवधवर्णनम् हिरण्याक्षं तावत् वरद भवतन्वेषणपरं चरन्तं सांवर्ते भवसि निजजङ्गा परिमिते भवद्भक्तो गत्वा कपटपटुति नारदमुनिः शनैरुचे नन्दन् तनुजमपि निन्दं स्तव बलम् समायावी विष्णुर्हरति भवती यां वसुमतीं प्रभो कष्टं किमितमिति तेनाभिगतितः नदन् क्वासौ क्वासा विदितमुनिता दर्शितपतः भवन्तं सम्प्राप्त धरणिधरमुद्यन्तमुदकात् अहो आरण्योऽयं बृहयिति हसन्तं बहुतरैः दुरुक्तैर्विद्यन्तन् इति सुतमवज्ञाय भगवन् महीन्द्रष्टाद्रंशा शिरसि चकितां स्वेन महसा पयोद्धावधाय प्रसवमुदयुङ्क्ता मृतविधौ गदापानौ दैत्ये तवमभिगृहीतोन्नतगतः युद्धेन क्रीडन् घटघटरवोत्कुष्टवियता ननोलोकौ सुख्यान् मिलति सुरसङ्गे धृतममुं निरन्द्यासन्ध्याताः प्रथममिति दात्रा जगदीशे कदोन्मे मर्ते तस्मिन्
तव खलु गतायान् विदितमुपः कदा घातान् भूमौ झटिति पतिताय महभोः हृदि स्मेरासस्त्वन् तनुचकुलनिर्मूलरचनं महाचक्रं संस्मृत्वा करभुवि ददो नरुरुचिषे ततः शूलङ्काल प्रतिमरुष दैत्ये वृषचति त्वदीयै चिन्तत्येतत् करकलितचक्रप्रहरणात् समारुष्टो मुष्ट्यां सकलो विदुं स्वां समतनोत् घनत्माये माया स्वदी किल मोहनकरीः भवचक्रज्योतिष गणनवनिपातेन विदुते ततो माया चक्रे विदित घनरोषान्तमनसं गरिष्ठाभिर्मुष्टि प्रकृतिभिरभिघ्नन्तमसुरम् स्वपादाङ्गुष्ठेन श्रवणपदमूले निरवधिः महाकाया सोऽयन् तव करसरोज प्रतिष्ठितः गलद्रक्तो वक्त्रात् पददृशे श्लाघित हतः तथा त्वात् मुक्ताम प्रथम भर विद्योति कृतयाः मुनीन्द्र सान्द्राभेस् श्रुतिभिरणुवन्नत्वरतनुं त्वदिच्छन्तो रोम स्वपिकुश गणश्चक्षुति चक्षुषी धृतं चतुर्होतारोदङ्ग्रौ सुरपि वतने चोदरयिढा ग्रह जिह्वायान्ते परपुरुष कर्णेञ्च समसाः विभो सोमो वीर्यन् वरदकलदेश युपशतः मुनीन्द्रैरित्यादि स्तवनमुखैर्मोदितमनाः महीयस्या मूर्त्या विमलतरकीर्त्या च विलसन् स्वतिष्ण्यं सम्प्राप्त सुकरसविहारी मधुरिपो हिरन्द्यारोमं मे सकलमपि वातालयपते इति श्रीमन्नारायणीये हिरण्याक्षवधवर्णनं नाम त्रयोदशं दशकं समाप्तं नारायणाखिल गुरु भगवन्नमस्ते नारायणाखिल गुरु भगवन्नमस्ते ॐ नमो भगवते वासुदेवाय ॐ श्री कृष्णाय परब्रह्मणे नमः अथ श्रीमन्नारायणीयं त्रयोदशं दशकं हिरण्याक्षवधवर्णनम् हिरण्याक्षं तावद्वरदभवदन्वेषणपरम् चरन्तं सावर्ते पयसि निजजङ्घा परिमिते भवद्भक्तो गत्वा कपटपटुधिर्नारदमुनिः शनैरुचे नन्दन्दनुजमपि निन्दन्स्तव बलम् समायावी विष्णुर्हरति भवदीयां वसुमतिं प्रभो कष्टं किमिदमति तेनाभिगदितः नदन् क्वासौ क्वासाविति समुनिना दर्शितपथः भवन्तं सम्प्राद्धरणि धरमुद्यन्तमुदकात् अहो आरण्योऽयं मृग इति हसन्तं बहुतरैः दुरुक्तैर्विध्यन्तं दितिसुतमवज्ञाय भगवन्
महीन्द्रष्ट्वा दंष्ट्रा चकितां स्वेन महसा पयोधाबाधाय प्रसभमुदयुङ्क्था मृधविधौ गदापाणौ दैत्ये त्वमपि हि गृहीतोन्नतगदः नियुद्धेन क्रीडन् घटघटरवोद्घुष्टवियता रणालोकौत्सुक्यान्मिलति सुरसङ्घे द्रुतममुम् निरुन्ध्या सन्ध्यातः प्रथममिति धात्रा जगदिशे गदोन्मर्दे तस्मिंस्तव खलु गदायान्दिति भुवः गदाघाताद् भूमौ झटिति पतिताया महः भोः मृदुस्मेरास्यस्त्वन् दनुजकुलनिर्मूलचणं महाचक्रं स्मृत्वा करभुवि दधानो रुरुचिषे ततः शूलं कालप्रतिमरुषि दैत्ये विसृजति त्वयिच्छिन्दत्येन करकलितचक्रप्रहरणात् समारुष्टो मुष्ट्या स खलु विदुदं स्वां समतनो गलन्माये मायास्त्वयि किल मोहनकरीः भवच्चक्रज्योतिष्कणलवनिपातेन विधुते ततो मायाचक्रे विततघनरोषान्धमनसं गरिष्ठाभिर्मुष्टि प्रहृतिभिरभिघ्नघ्नन्तमसुरं स्वपादाङ्गुष्ठेन श्रवणपदमूले निरवधिः महाकायः सोऽयं तव चरणपातप्रमुथितः गलद्रक्तोपक्त्रादपतदृशिभिः श्लाघितहतिः तदा त्वामुद्दां प्रमदभरविद्योतिहृदयाः मुनीन्द्राः सान्द्राभिः स्तुतिभिरनुवन्नध्वरतनुं त्वचिच्छन्दो रोमस्वपि कुशगणश्चक्षुषि घृतं चतुर्होतारोग्रौ सृगपि वदने चोदर इडा ग्रहा जिह्वायान्ते परपुरुषकर्णे च चमसाः विभो सोमो वीर्यं वरदगलदेशेऽप्युपसदः मुनीन्द्रैरित्यादिस्तवनमुखरैर्मोदितमनाः महीयस्या मूर्त्या विमलतरकीर्त्या च विलसन् स्वधिष्ण्यं सम्प्राप्तः सुखरसविहारी मधुरिपो निरुन्ध्यारोगं मे सकलमपि वातालयपते इति श्रीमन्नारायणीये हिरण्याक्षवधवर्णन नाम त्रयोदशं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते हरिः ओम् ॐ श्री गुरुभ्यो नमः ॐ नमो भगवते वासुदेवाय ॐ श्री कृष्णाय परब्रह्मणे नमः अथ श्रीमन्नारायणीयं त्रयोदशं दशकं हिरण्याक्षवधवर्णनम् हिरण्याक्षं तावत् वरदभवद्वन्वेषणपरं चरन्तं सावर्ते पयसि निजजङ्घापरिमिते भवद्भक्तो गत्वा कपटपटुधीर्नारदमुनिः शनैरुचे नन्दन् तनुजमपि निन्दं स्तवबलम् समायावी विष्णुर्हरति भवदीया वसुमती प्रभो कष्टं कष्टं किमिदमिति तेनाभिगदितः नदन् क्वासौ क्वासाविति समुनिना दर्शितपतः भवन्तं सम्प्राप धरणिधरमुद्यन्तमुदकात् अहो आरण्योऽयं
मृग इति हसन्तं बहुतरैः दुरुक्तैर्विध्यन्तन् इति सुतमवज्ञाय भगवन् महीन् दृष्ट्वा दंष्ट्रा शिरसि चकितां स्वेन महसा पयोधावाधाय प्रसभमुदयुङ्खावृदविधौ कदा पाणौ दैत्ये त्वमपि हि गृहीतो नतगदः नियुद्धेन क्रीडन् घटघटरवोद्घुष्टवियता रणालोकौत्सुक्यान् मिलति सुरसङ्घे द्रुतममुम् निरुन्ध्या सन्ध्यातः प्रथममिति धात्रा जगदिशे गदोन्मर्ते तस्मिन् तव खलु गदायान्तिति भुवः गदाघाताद् भूमौ झटिति पतिताया महहबोः मृदुस्मेरात्यस्त्वन् दनुजकुलनिर्मूलनचणम् महाचक्रं स्मृत्वा करभुवि दधानोरुरुचिषे ततः शूलङ्काल प्रतिमऋषि दैत्ये विसृजति त्वयिच्छिन्दत्येन करकलितचक्रप्रहरणात् समारुष्टो मुष्ट्या स खलु वितुदं स्वां समतनोत् गलन्माये मायास्त्वयि किल जगन्मोहनकरीः भवच्चक्रज्योतिष् कणलवनिपातेन विधुते ततो माया चक्रे विततघनरोषान्धमनसम् गरिष्ठाभिर्मुष्टिप्रहृतिभिरभिघ्नन्तमसुरम् स्वपादाङ्कुष्ठेन श्रवणपदमूले निरवधिः महाकाय सोऽयन् तव चरणपात प्रमथितः गलद्वक्तो वक्त्रात् अपतदृष्टिभिः श्लाघितहतिः तदा त्वामुद्दाम प्रमदभरविद्योतिहृदयाः मुनीन्द्रासान्ध्राभिस्तुतिभिरनुवन्नत्वरतनुम् क्वचिच्छन्दो रोम स्वपि कुशगणश्चक्षुषि घृतम् चतुर्होतारोघ्रौ सृगपि वदने चोदर इडा ग्रहाजिह्वायान्ते परपुरुषकर्णे च चमसाः विभो सोमो वीर्यौ वरदगलदेशेऽप्युपसदः मुनीन्द्रैरित्यादिस्तवनमुखरैर्मोदितमनाः महीयस्या मूर्त्या विमलतरकीर्त्या च विलसन् स्वधिष्ण्यं सम्प्राप्त सुखरसविहारी मधुरिपो निरुन्ध्यारोगं मे सकलमपि वातालयपते इति श्रीमन्नारायणीये हिरण्याक्षवधवर्णनं नाम त्रयोदशं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते। हरिः ओम् श्रीगुरुभ्यो नमः। ओम् नमो भगवते वासुदेवाय। ओम् श्रीकृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयम् त्रयोदशं दशकम् हिरण्याक्षवतवर्णनम्। हिरण्याक्षं तावत् वरदभवदन्वेषणपरम् चरन्तं सांवर्ते पयसि निजजङ्गापरिमिते भवद्भक्तो गत्वा
कपटपडुधीर्नारद मुनिः शनैरुचे नन्दन् धनुजमभिनिन्दन् स्तवकरम् समायावि विष्णोर्हरति भवदीयां वसुमतीं प्रभो कष्टं किमिदमिति तेनापि गदितः नदन् क्वासौ क्वासा विधिसमुनिना दर्शितपथः भवन्तं सम्प्राप धरणिधरमुद्यन्तमुदगात् अहो आरण्योऽयं मृग इति हसन्तं बहुतरैः दुरोक्तैर्विद्यन्तं दिदिसुतमवज्ञाय भगवन् महीं दृष्ट्वा दंष्टा शिरसि चकितां स्वेन महसा वयोधावाधाय प्रसभमुदयुङ्क्तामृतविदौ कदा बाणौ दैत्ये त्वमपि गृहीन्तोन्नदगतो नियुद्धेन क्रीडन् गडगडरवोत् पुष्टवियतारणोलोको सुख्यान् मिलति सुरसङ्घे धृतममुं निरन्त्या सन्त्यातः प्रथममिति दात्रा जगदिशे गतोन्नते तस्मिन् तव खलु गदायां दिदि भुवो गदागादाद् भूमौ जडिति पतितायामहह भोः मृदस्मेराय स्वं धनुजकुल निर्मूलनचणम् महाचक्रं स्मृत्वा करभुवि तदानोरुचिषे तदशूलं काल प्रतिमर्षि दैत्ये विसृजति त्वयि चिन्तत्येन करकलितचक्र प्रहरणात् समारुष्टो मुष्ट्या सकल विरुदं स्वां समदनोत् गलन्माये माया स्वै किल जगन्मोहनकरीः भवच्चक्र ज्योतिष्कणलवनिपातेन विदुते ततो माया चक्रे विदद घनरोषान्धमनसं गरिष्ठाभिर्मुष्टि प्रकृतिभिरभिग्रन्थमसुरं कराग्रेण स्वेन श्रवणपदमूले निरवधिः महाकाय सोऽयं तव कर सर्वुज प्रमथितो कलत्रक्तो वक्त्रदबदर्शभिः साहिदगतिः तदा द्वामुद्दाम प्रमदभर विद्योदिहृदयाः मुनीन्द्रा सान्द्राभिः स्तुतिभिरनुवन्नत्वरतनुम् क्वचिच्छन्दो रोमस्वभिकुचगणश्चक्षुषिघृतम् चतुर्होतारोङ्ग्रौ सुगभिवदने चोदरयिडा ग्रहा जिह्वायां ते परपुरुष कर्णे च समसः विभो सोमो वीर्यं वरदगलदेशेऽप्युपसदः मुनीन्द्रैर्यद्यादे स्तवनमुखरैर्मोदितमनाः महीयस्यामूर्त्या विमलतरकीर्त्या च विलसन् स्वदृश्यं सम्प्राप्तः सुकरसविहारी मधुरिपो नरन्द्यारोगं मे सकलमपि वादालयपते इति श्रीमन्नारायणीये हिरण्याक्षवतवर्णनं नाम त्रयोदशं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते ॐ श्री गुरुभ्यो ॐ नमो भगवते वासुदेवाय श्रीकृष्णाय परब्रह्मणे नमः अथ श्रीमन्नारायणीयं त्रयोदशं दशकं हिरण्याक्षवधवर्णनम् हिरण्याक्षं तावद् भरत भवदन्वेषणपरम् चरन्तं संवर्ते पयसि निज जङ्घा परिमिते भवद्भक्तो गत्वा कपटपटुधीर्नारद मुनिः शनैरुचे नन्दन् धनुजमपि निन्दं स्तव फलम् समायावि विष्णुर्हरति भवदीयां वसुमतीं प्रभो कष्टं किमिदमिति नेतेनाभिगदितः नदन् क्वासौ क्वासा विति समुनिना दर्शितपथः भवन्तं सम्प्रापद्धरणिधरमुद्यन्तमुदका अहो आरण्योऽयं मृग इति हसन्तं बहुतरैः दुरुक्तैर्विद्यन्तं दितिसुतमवाज्ञाय भगवन् महीं दृष्ट्वा दंष्ट्रा शिरसि चकितां स्वेन महसा पयोधावाधाय प्रसभमुदयुङ्क्तामृधविदौ गदापाणौ दैत्ये त्वमपि हि गृहीतोन्नतगदः
नियुद्धेन क्रीडन् घटघटत्रवोद्घुष्टवियताम् रणालोकौ सुख्यात् मिलति सुरसङ्घे धृतममुम् निरुन्ध्याः सन्ध्यातः प्रथममिति धात्रा जगदिशे गदोन्मर्दे तस्मिन् तव खलु गदायान् दितिभुवः गदाघातात् भूमौ झटिति पतितायामहः भोगो मृदुस्मेरायस्त्वं तनुजकुल निर्मूलनचणम् महाचक्रं स्मृत्वा करभुवि दधानोरुरुचिषे ततः शूलङ्कालं प्रतिमरुषि दैत्ये विसृजति त्वयि चिन्तत्येन करकलितचक्रप्रहरणात् समारुष्टो मुष्ट्या सकलु विदुदं स्वां समतनोत् गलन्माये माया स्वयि किल जगन् मोहनकरीः भवच्चक्रज्योतिष्कणलवनिपातेन विदुते ततो माया चक्रे वितत घनरोषान्धमनसम् गरिष्ठाभिर्मुष्टि प्रहृतिभिरभिद्यन्तमसुरम् स्वपादाङ्गुष्ठेन श्रवणपदमूले निरवधीः महाकायः सोऽयं तव चरणपात प्रमथितो गलद्रक्तो वक्त्रादपनदृशिभिः श्लाघितहतिः तदा त्वामुद्दाम प्रमद भरविद्योतिहृदयाः मुनीन्द्राः सान्द्राभिः स्तुतिभिरनुवन्नध्वरतनुम् त्वचिच्छन्दो रोमस्वपि कुशगणश्चक्षुषि धृतम् चतुर्होतारोऽङ्ग्रौ तृगपि वदने चोदरयिडा गृहाजिह्वायान्ते परपुरुषकर्णे च चमसः विभो सोमो वीर्यम् वरदगलदेशेऽप्युपसदः मुनीन्द्रैरित्यादिस्तवनमुकरे मोदितमनाः महीयस्यामूर्त्याम् विमलतरकीर्त्या च विलसन् स्वधिष्ण्यम् सम्प्राप्तः सुकरस विहारी मधुरिपो निरुन्ध्यारोगम् मे सकलमपि वातालयपते इति श्रीमन्नारायणीये हिरण्याक्षवदवर्णनन् नाम त्रयोदशं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते ॐ श्री गुरुभ्यो नमः हरिः ॐ नमो भगवते वासुदेवाय ॐ श्रीकृष्णाय परब्रह्मणे नमः अथ श्रीमन्नारायणीयं त्रयोदशं दशकं हिरण्याक्षवधवर्णनम् हिरण्याक्षन्तावद्वरद भवदन्वेषण परं चरन्तं सांवर्ते पयसि निजजङ्घा परिमिते भवद्भक्तो गत्वा कपटपटुधीर्नारदमुनिः शनैरुचे नन्दन् दनुजमपि निन्दं स्तव बलम् समायावी विष्णुर्हरति भवदीयां वसुमतीम् प्रभो कष्टं किमिदमिति तेनाभिगदितः नदन् क्वासौ क्वासाविति स मुनिना दर्शितपथः भवन्तं सम्प्रापद्धरणिधरमुद्यन्तमुदकात्
अहो आरण्योऽयं मृग इति हसन्तं बहुतरैः दुरुक्तैर्विध्यन्तं दितिसुतमवघ्नाय भगवन् महीन् दृष्ट्वा दंष्ट्रा शिरसि चकितां स्वेन महसा पयोधावाधाय प्रसभमुदयुङ्क्ता वृथविधौ गदापाणौ दैत्ये त्वमपि हि गृहीतोन्नतगदः नियुद्धेन क्रीडन् घटघटरवोद्घुष्टवियता रणालोकौत्सुक्यान्मिलति सुरसङ्घे द्रुतममुं निरुन्ध्या सन्ध्यातः प्रथममिति धात्रा जगदिशे गदोन्मर्ते तस्मिं तव खलु गदायान्दिति भुवः गदाघातात् भूमौ झटिति पतितायामहः भोः मृदुस्मेरायस्त्वन्दनुजकुलनिर्मूलनचनं महाचक्रं स्मृत्वा करभुवि दधानोरुरुचिषे ततः शूलङ्कालप्रतिमऋषि दैत्ये विसृजति त्वयि छिन्दत्येन करकलितचक्रप्रहरणा समारुष्टो मुष्ट्या स खलु विदुदं स्वां समतनो गलन्माये माया त्वयि किल जगन्मोहनकरीः भवच्चक्रज्योतिष्कणलवनिपातेन विधुते ततो मायाचक्रे विततघनरोषान्धमनसं गरिष्ठाभिर्मुष्टिप्रहृतिभिरभिघ्नन्त मसुरम् स्वपादाङ्गुष्ठेन श्रवणपदमूले निरवधिः महाकायः सोऽयं तव चरणपादप्रमथितः गलद्रक्तो वक्त्रादपददृष्टिभिः श्लाघितः तिः तदा त्वामुद्दामप्रमदभरविद्योतिहृदयाः मुनीन्द्राः सान्द्राभिस्तुतिभिरनुवन्नध्वरतनुम् त्वचिच्छन्दो रोमस्वपि कुशगणश्चक्षुषि घृतम् चतुर्होतारोङ्घ्रौ सृगपि वदने चोदर इडा ग्रहा जिह्वायान्ते परपुरुषकर्णे च चमसः विभो सोमो वीर्यौ वरदगलदेशेऽप्युपसदः मुनीन्द्रैरित्यादिस्तवनमुखरैर्मोदितमनाः महीयस्या मूर्त्या विमलतरकीर्त्या च विलसन् स्वदिष्ट्यं सम्प्राप्तः सुखरसविहारी मधुरिपो निरुन्ध्यारोगं मे सकलमपि वातालयपते इति श्रीमन्नारायणीये हिरण्याक्षवधवर्णनं नाम त्रयोदशं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते। ॐ नमो भगवते वासुदेवाय। ॐ श्रीकृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयं त्रयोदशं दशकं हिरण्याक्षयुद्धवर्णनम्। हिरण्याक्षं तावत् भरतभवदन्वेषणपरं चरन्तं सांवर्ते पयसि निजजङ्घापरिमिते भवद्भक्तो गत्वा कपटपटुभिः नारदमुनिः शनैरोचे नन्दन् धनजमपि निन्दं स्तव बलम् समायावी विष्णुः हरति भवदीयां वसुमतीं प्रभो कष्टं कष्टं किमिदमिति तेनाभिगतितः नदन् क्वासौ इति स मुनिना दर्शितपथः भवन्तं सम्प्रापत् धरणिधरमुद्यन्तमुदकात् अहो आरण्योऽयं मृग इति हसन्तं बहुतरैः धुरुक्तैर्विध्यन्तं दितिसुतमवज्ञाय भगवन् महीन्द्रष्ट्वा दंष्ट्रा शिरसि चकितां स्वेन महसा पयोधो आधाय प्रसभमुदयुङ्क्ता वृथविधौ
गदापाणोदैत्ये त्वमपि हि गृहीतोन्नतगतः नियुद्धेन क्रीडन् घटघटरवोद्घुष्टनिर्यता रणालोकोत्सुक्यान् मिलति सुरसङ्घे धृतममुम् निरुन्ध्या सान्ध्यातः प्रथममिति धात्रा जगदिशे गदोन्मर्दे तस्मिन् तव खलु गदायां दितिभुवः गदाघाता धूमो झटिति पतितायां महः भोः मृदुस्मेरास्यस्त्वं दनुजकुलनिर्मूलनक्षणम् महाचक्रं स्मृत्वा करभुवि दधानोरुचिषे ततः शूलङ्कालप्रतिम ऋषि दैत्ये विसृजति त्वयि छिन्दत्येन करकलितचक्रप्रहरणात् समारुष्टो मुष्ट्या स खलु विद्युतं स्वां समतनोत् गलन्माये मायाः त्वयि किल जगन्मोहनकरीः भवच्चक्रज्योतिष्कनलवनिपातेन विधुते ततो माया चक्रे वितत घनरोषान्ध्रमनसम् गरिष्ठाभिर्मुष्टि प्रकृतिभिः अभिघ्नन्तमसुरम् स्वपादाङ्गुष्ठेन श्रवणपदमूले निरवधिः महाकायस्योऽयं तव चरणपातप्रमथितः गलद्रक्तो वक्त्रात् अपतत् ऋषिभिः श्लाघितहतिः तदात्मामुद्दाम प्रमथभर विद्योतिहृदयाः मुनीन्द्रा सान्द्राभिः सुधिभिरनुवन्नध्वरतनुम् त्वचिच्छन्दो रोमस्वपि कुशगणः चक्षुषि घृतम् चतुर्होतारोङ्घ्रौ सृगपि वदने चोदरगिडा ग्रहा जिह्वायान्ते परपुरुषकर्णे च चमसाः विभो सोमो वीर्यं वरदगलदेशेऽपि वसदः मुनीन्द्रैरित्यादि स्तवनमुखरैः मोदितमनाः महीयस्या मूर्त्या विमलतरकीर्त्या च विलसन् स्वधिष्ण्यं सम्प्राप्तः सुखरसविहारी मधुरिपो निरुन्ध्या रोगं मे सकलमपि वातालयपते इति श्रीमन्नारायणीये हिरण्याक्षवधवर्णनं नाम त्रयोदशं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते ओम श्री हरे नमः। ओम नमो भगवते वासुदेवाय। ओम श्री कृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयं त्रयोदशं दशकं हिरण्याक्षवधवर्णनम्। हिरण्याक्षन्तावदवरद भवदन्वेषण परं चरन्तं संवर्ते पयसि निजजङ्घा परिमिते भवद्भक्तो गत्वा कपटपटुधीर नारद मुनिः शनैरुचे नन्दन दनुजमपि निन्दं स्तव बलम् समायावि विष्णुर्हरति भवधियं वसुमतीं प्रभो कष्टं कष्टं किमिदमिति तेनाभिगतितः नदनक्वासौ क्वासाविति समुनिना दर्शितपथः भवन्तं सम्प्रापदधरणिधरमुद्यन्तमुदकात् अहो आरण्योऽयं मृग इति हसन्तं बहुतरैः दुरक्तैर्विध्यन्तन्दिति सुतमवज्ञाय भगवन् महीन्द्रष्ट्वा दंष्ट्रा शिरसि चकितां स्वेन महसा पयोधावाधाय प्रसभमुदयुङ्क्ता मृधविधौ गदापानौ दैत्यत्वमपि हि गृहीतोन्नतगदः नियुद्धेन क्रीडन घटघटरवोद्घुष्टवियता रणालोकोत्सुक्यादमिलति सुरसङ्घे धृतममुं निरुन्ध्याः सन्ध्यातः प्रथमिति धात्रा जगदिशे गदोन्मर्दे तस्मिन् तव खलु गदायान्दिति भुवः गदाघातादभूमो झटिति पतितायामहः भोः मृदुस्मेरास्यस्त्वन् दनुजकुलनिर्मूलनचनं महाचक्रं स्मृत्वा करभुवि दधानोरुचिषे
ततः शूलं कालप्रतिमऋषि दैत्यै विसृजति त्वयि छिन्दन त्वयि त्वयि च छिन्दत्तेन करकलितचक्रप्रहरणात् समारुष्टो मुष्ट्या स खलु विदुदं स्वां समत्तनोत् गलन्माये मायास्त्वयि किल गगन्मोहनकरीः भवच्चक्रज्योतिष्करलव निपातेन विधुते ततो मायचक्रे वितत घनरोषान्धमनसं गरिष्ठाभिर्मुष्टिप्रहृतिभिर्विघ्नन्तमसुरम् स्वपादाङ्गुष्ठेन श्रवणपदमूले निरवधिः महाकायस्सोऽयं तव चरणपात प्रमथितः कलद्रक्तो वक्त्राद अपत विश्लाघितः तदा त्वामुद्दाम प्रमदभर विद्योतिहृदयाः मुनीन्द्राः सान्द्राभिस्तुतिभिरनुवनध्वरतनुम् त्वच्चिच्छन्दो रोमस्वपि कुशगणश्चुक्षिघृतं चतुरहोतारुङ्घ्रौ सृगपि वदने चोदर इडा ग्रहा जिह्वायान्ते परपुरुषकर्णे च चंसाः विभो सोम वीर्यं वरद गलदेशेऽप्युपसदः मुनीन्द्रैरित्यादि स्तवनमुखरैर्मोदितमनाः महीयस्य मूर्त्या विमलतरकीर्त्या च विलसन् स्वधिष्ण्यं सम्प्राप्त सुखरस विहारि मधुरिपो निरुन्ध्यारोगं मे सकलमपि वातालयपते इति श्रीमन्नारायणीये हिरण्याक्षवधवर्णनं नाम त्रयोदशं दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते।